श्रीगणेशाय नमः। ॐ श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ गणन्यासः। हरिः ॐ मनो ज्योतिर्जुगतां मा यस्य बृहस्पतिर्यज्ञमिमन्तनो त्वरिष्टं जन्यगुं तमिमं दधातु विश्वे देवास इह मादयन्तामोऽप्रतिष्ठ। ॐ हृदयाय नमः। ॐ अवोदिग्निः समिधा जनान् प्रतिदेनुमिवायति मुखातं यो वा इव प्रभयामुज्जिहानाः प्रभानवः शिश्रतेनाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आदातमग्निं कविगुं सम्राजमतिथिञ्जनान् मासन्नापात्रं जनयन्त देवाः। ॐ शिखाये वौखट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमत्वाराज ऋतेनानुवस्ताम् उरोर्भरीयोर्वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। ॐ कवचाय हुम्। ॐ विश्वतक्षचुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यं दमति सम्पतत्रैर्द्याव भूमि जनयन् देव एकः। ॐ नितत्राय वौखट्। ॐ मानस्तो केतन इमान आयुखिमानो गोकुमानो अश्वेकुरीरिकः मानो वीरानुद्रभामिनो वधीरेह विक्मन्तः सदमित्वा हवामहे। ओमस्त्राय फट्। ध्यानं मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहम्। ॐ श्रीगणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वचो मम आहमजानि गर्वधम त्वमजासि गर्वधम्मा गायत्री त्रिष्टु जगत्यनुष्टुपन्त्या सह बृहत्स्नेहा ककुब्जोचिभिः सम्यन्तु त्वा द्विपदा जा चतुपदा त्रिपदा जा षड्पदाः चन्दा जा चतचन्दाः शुचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दसः भृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकां पन्तामनुदृश्य धीरा अन्वाले वीरेरत्यो नरस्मिन् जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखां ज्योतिरेकं तन्मे मनः इव सङ्कल्पमस्तु। येन कर्माण्यपचो मणिकिडो जन्ये गिणवन्ति विदते कुधिराः यदपूर्वं दच्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतोद्धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनम् अविख्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु। अस्मिन्निशः सामजोगुङ्गिरस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरस्वानिव जन्मनुख्या न्येनीयतेभिः सुभिर्वाचिन इव इत्प्रतिष्ठं जदजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु।
हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वत्र स्मृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो जदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदेत्पुरुषः पादोश्चेयाभवत् पुनः ततो विक्वं विक्रामशासन न शने अभि ततो विराडजायत विराजो अधिपुरुषः सजातो अत्यरिच्य तपस्यात् भूमिमतो पुरः तस्माद्यज्ञात् सर्वभूतः संभृतं बृहदाज्यं पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दा गुंसि जज्ञिरे तस्माद्यदु तस्माद्दजायत तस्माद् स्वा अजायन्त जे केचो भयादतः गावोह जगिरे तस्मात् तस्माज्जाता अजावयः तं जन्यं वरेः प्रोचन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयश्च जे यत्पुरुषं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरपादा उच्यते ब्राह्मणोश्च मुखमासीत् बाहु राजन्यः कृतः उरो तदस्य दुद्वैश्यः पदव्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसि अन्तरिक्षगुंचिष्णोद्योः समवर्तत पदव्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् जत्पुरुषेण हविका देवा गण्यमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीक्म इद्मः तरद्धभिः सप्तास्यासन् परिधयस्त्रिः सप्ततमिधः कृताः देवा जद्यन्तन्वान् अवज्ञन् पुरुषं पशुं जन्येन जन्यमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्नातेहनाकं महिमानः सचन्त्र जत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृताः प्रीतिभ्यः रसास विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वम् जानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमान् बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वाज्यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वोज्यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्म जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यातस्य देव असन्वसे स्त्रीश्च ते लक्ष्मी च पत्न्यापहोरात्रे पार्श्वेन चित्राणि रूपमस्मिन् व्याक्तम् इष्णन्निकाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ आचुः शिशानो वृषभो न भीमो घनाघनः शोभणश्चरेखणीनां सङ्क्रन्दनो निमिष एकवीरः शतगुंसेन अजयशाकमिन्द्रः सङ्क्रन्दनेन निमिकेन जिष्णुना जुत्कारेण दुःशवनेन जिष्णुना तदिन्द्रेण जयत तत्सहं द्वं जुर्धो नर इकुहस्तेन विष्णु स इकुहस्तेः सनिखं गिरिविवशी स गुं स्रष्टा स युध इन्द्रो गणेन स
स्वगुं सृष्टजि सोमपा बाहु सद्युग्रधन्वा प्रतिहिता बृहस्ता बृहस्पते परिदीया अथेन रक्षोहा मित्रा अपबाधमानः प्रभञ्जस्सेनाः प्रमिणोज्युधा जयन्नस्माकमेद्य वितारथानां बलविन्यायस्तवीरः प्रवीरः सह स्वान्वाजी सहमान उग्रः अभिवीरो अभिसद्वासहोजा जैत्रमिन्द्र रथमातिष्ठ गोवित गोत्रभिदं वज्रबाहुञ्जयन्तमध्वप्रवीणन्तमोजसा इमगुं च जाता अनुवीरयध्वमिन्द्रगुं च गायो अनुसगुं रभध्वम् अविगोत्राणि सहसा गाहमानो दयो वीरः ततमन्युरिन्द्रः दुश्चवनः कृतनाकाडयुध्योऽस्माकगुं सेन अवतु प्रयुषो इन्द्र आसान्येत बृहस्पतिर्दक्षिणाजन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीन् मरुतो जन्त्वग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुत गुंसद्य उग्रम् महामनसां भुवनस्य मानां घोघो देवान् जयतामुदस्तात् उद्धरेखयमघवन्नायुधा नित्यसत्त्वानामामकान् मनागुंसे उद्धृतन्वाजिनां वाजिना निद्रथानां जयतां जन्तुघोकाः अस्माकमिन्द्रः संवृते कुध्वजे क्वस्माकं ज इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवताहवेखु अमीखाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गान्यपे परेहि अभिप्रेहि न दहर्षुशोकैरन्धेना मित्रास्तमसा सचन्तां मा अवसृष्टा परापरत सरभ्ये ब्रह्मचकमुञ्चिते गच्छामित्रान् प्रपदोऽस्मामिकान् कञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः तरमजचतो उग्रावः सन्तु वाहवो न विख्या जथा सता असौजासेना मरुतः परेखामवेति न ओजसा स्पर्धमान ताङ्गोहततमसा पव्रतेन जथामि अन्यो अनन्यजानन् तत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदिति सर्वजचतो विश्वाः सर्वजचतो मर्माणि ते वर्मणाच्छादयामि सोमत्वा राजा ऋतेनानुवस्तां मा उरोर्वरीयोर्वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मध्वा युधन्यपता बविहृतं माब्बातजोतोज अभिरचति त्मना प्रजाः पुपोकपुरुधा विराजति उदुत्यञ्जातवेदसन् देवं वहन्ति केतवः ईशे विश्वाय सूर्यं जेना पावकचचसा भूरण्यन्तञ्जना अनुत्वं वरुण पश्यसि देव्या वदजो आगतगुं रथेन सूर्यत्वचा मध्वाजन्यगुं च मञ्जाते तं प्रज्ञदायं वेन चित्रं देवानां तं प्रज्ञदा पूर्वता विश्वते मथा ज्येष्ठताति वरैः खदगुं सर्विदं मा प्रतीचीनं ऋजनन्दो अचेधुनिमांसुं जयन्तमनुयासु वर्धसे अयं वेन सोदयस्पृतिगर्भा ज्योतिजरायु रजसो विमाने इममपागुं सङ्गमे सूर्यशचिचुन्न विप्रामति वीर्यन्ति इत्रं देवानामुदगादनीक चक्षुमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतथुकस आन ईडा विविधतेषु सति विश्वानरः सविता देव एतु अपि जथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीख जदद्यकक्षवृतहन्नुदगा अविसूर्य सर्वं तदिन्द्रते वशे तरणि विश्वधरे सतो ज्योतिक्रीडसि सूर्य विश्वमाभासिरोचनं सूर्यस्य देवत्वं तन्महित्वं मर्यात् कतोद्विततगुं सञ्जभार जदेदयुक्तहरितः तदस्थाद्राद्रात्रिवासस्तनुते चिमस्मै तन्मित्रस्य वरुणस्याभिषक्त्ये सूर्यो रूपं किनुतेद्यो रूपस्ते अनन्तमन्युदृशदस्य पाजः कृष्णमन्यधरितः संभरन्ति वड्महा असि सूर्यवडा इत्यमहा असि
महते सतो महिमा पनश्यतेऽद्या देवमहा असि वर्षूर्जस्रवसा महा असि सत्रा देवमहा असि मन्हा देवानामसूर्यः पुरोहितोऽभ्युज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदीन्द्र च भस्यत वसूनि जाते जनमान ओजसा प्रतिभागन्नदिधिम् अद्या देवा उदिता सूर्यशनिरगुंहसः विवृता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्योः आकृष्णेन रजसा वर्तमानो निवेतयन्नमृतं मर्त्यञ्च हिरण्येन सवितारथेन देवो ज्योतिभुवनानि पश्यन् ॐ भुवः ॐ स्वः हरिः ॐ नमस्ते रुद्रमन्यव उतोतैकवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिव तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः नामि गुङ्गिरिचन्त हस्ते विवर्गतवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगता शिवेन वचसा त्वा गिरिसाख्या वदामसि जथा नः सर्वमिज्जगदय स्म गुंसुमना असत अद्य वोचदधिवक्ता प्रथमोऽध्यायभ्यभिकक अहिंस सर्वाञ्जं वयं सर्वाञ्च जातु धान्योद्धराचिः पराशुवा असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जयचैनगुं रुद्रः अभितो दिक्षु स्त्रिताः सहस्रशोभैखाग्नेड इमहे असौजो वसर्वति नीलग्रीवो विलोहितः उतैनङ्गोपा अधिशनधिचनुदाज्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षायमि युखे अथो जे अचसत्वानो अन्तेभ्यो करन्नमः प्रमुञ्च धननस्तमुभय रात्म्योर्जामा जाश्चते हस्तैखवः पराता भगवो वप विजन्दनो कपर्दिनो विशल्य माणवा उत अनेतन्नस्य जा इखव आभुरशनिकङ्गदे जाते हे त्रिमि दुष्टमहते बभूवते धनो तयास्मान् विश्वतयस्मयस्मया परिभुजा परिते धन्वनो हेतिरस्मा वेणतो विश्वतः अथोज इकुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहताच्च सते कुदे निशीर्जशल्यान मुखा शिवो नः सुमना भव नमस्त आयुधायान तताय धृष्णवे उभाभ्य मुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्वकमान उच्यन्तमुतमान उचितं मानो वदेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिकः मानस्तोकेतन एमान आयुखिमान कोकुमानो अश्वैकुरीरिकः मानो वीरानुद्रवामिनो वधीर्यः विक्मन्तः चदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भुः हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीगुपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः सप्तेतो विष्णोः शूरसि विष्णोर्ध्रुवसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वतवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रतमनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरातरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां
ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम इमो नामाशिष्वधितिष्ठे पिता नमस्ते अस्तु ममायिगुं चीः निवर्तयाम्य युकेनाध्याय प्रजननाय रायस्पोकाय सुव्रजास्त्वाय सुविरजाय विश्वानि देव सवितुर्दुरितानि परासुव जद्भर्दन्तन्न आसुव द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे खाम्बा एकवेदानागुंरसोदस्सामः सर्वे खामेवैनमे तद्वेदानागुंरसेन विकिञ्चति ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः ॐ अनेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्करमहारुद्राः प्रीयतां न मम ॐ श्रीसाम्ब सदाशिवार्पणमस्तु।